प्रथमं श्रीधरं विद्या, द्वितीयं रघुनायकं, तृतीयं रामचन्द्रं च, चतुर्थं रावणान्तकं, पञ्चमं लोकपूज्यं च, षष्ठमं जानकीपतिं, सप्तमं वासुदेवं च, श्रीरामं चाष्टमं तथा, नवमं जलदश्यामं, दशमं लक्ष्मणाग्रजम्, एकादशं च गोविन्दं, द्वादशं सेतुबन्धनम्, द्वादशैतानि नामानि यः पठेत् श्रद्धयान्वितः, अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम्, अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणम्, ब्रह्महत्यासुरापानं गोहत्यादिनिवारणम्, सप्तवारं पठेन्नित्यं सर्वारिष्टनिवारणम्, ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः, अश्वमेधशतं पुण्यं ब्रह्मलोके गमिष्यति। इति श्रीरामद्वादशनामस्तोत्रम्।